वैष्णवी श्रूयते? आं श्रूयते महोदय। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम् अथ माहेश्वराणि सूत्राणि अ इ उन ऋग ए ओम ऐ औच हयवरट लन ञमगणनं जभै घडदश जबगडदश खप चट त चटतो कपैष ससर हल इति माहेश्वराणि सूत्राणि। अथ अष्टाध्यायी सूत्रपाठः चतुर्थोऽध्यायः द्वितीयः पादः। धन्वयो धन्वयोपधाद्वि धन्वयोपधाद्वि प्रस्थपुरवहान्ताच्च प्रस्थपुरवहान्ताच्च रोपधेतोः प्राचाम् प्राचाम् जनपदतदवध्योश्च अवृद्धादपि बहुवचन विषयात् कच्छाग्निवक्त्रवर्तोत्तरपदात् धूमादिभ्यश्च नगरात् कुत्सनप्रावीण्ययोः अरण्यान्मनुष्ये विभाषा कुरु युगन्धराभ्याम् मद्रवृज्योः कन् कोपधादन् कच्छादिभ्यश्च मनुष्यतस्थयोर्वि अपदातौ साल्वात् अपदातौ साल्वात् गोयवागोश्च गर्तोत्तरपदाच्छः गहादिभ्यश्च प्राचाङ्कटादेः राज्ञः कच वृद्धादकेकान्तको कोपधात् कन्थापलदन
कन्थापलदनगरग्राम कन्थापलदनगरग्राम कन्थाफलदनगरग्राम हृदोत्तरपदात् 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 पर्वताच्च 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 विभाषा मनुष्ये विभाषा मनुष्ये विभाषा मनुष्ये कृकणपर्णात् भारद्वाजे कृकणपर्णाद् भारद्वाजे कृकणपर्णाद् भारद्वाजे तेन सास्मिन्ठैक्रमादिभ्यो जनपदेभ्युप्रागपाद्धन्ववृद्धात् पञ्च तेन सास्मिन्ठैक्रमादिभ्यो जनपदेद्युप्रागपाग्धन्ववृद्धात् पञ्च तेन सास्मिन्ठैक्रमादिभ्यो जनपदेद्युप्राग्पाग्धन्ववृद्धात् पञ्च इति पाणिनीयसूत्रपाठे चतुर्थाध्याये द्वितीयः पादः इति पाणिनीयसूत्रपाठे चतुर्थाध्याये द्वितीयः पादः इति पाणिनीयसूत्रपाठे चतुर्थाध्याये द्वितीयः पादः उत्तमम् धन्यवादः धन्यवादः कल्याणी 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 भगिनी प्रथमपादं वदति वा अस्तु वदतु प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्तितौ कुप्तिच्किभ्यः सन् मान् बद्धदांशाभ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तृकादिच्छायां वा सुपात्मनः क्वचित् काम सुपात्मनः क्वचित् काम्यच्च उपमानादाचारे कर्तुः किंसलोपश्च भृशादिभ्यो भुव्यच्वर्लोपश्च हलः लोहितादिडाज्भ्यः केशित् कष्टाय क्रमणे कर्मणो रोमन्थतपोभ्यां वर्तिसरोः बाष्पोष्मभ्यामुद्वमने शब्दवैरकलहाभ्यकण्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रङ्गः क्वचित् उच्चभाण्डचीवराह्निङ् मुण्डमिश्रश्लक्ष्णलवणव्रतवस्त्रहलकलकृततूष्टेभ्यो णिच धातोरेकाचो हलादेः क्रियासमभिहारेयङ् नित्यं कौटिल्ये गतौ लुपसदचरजपजभदः दशगृभ्यो भावगर्हायां सत्यापपाशरूपवीणातुलश्लोकसेना लोमत्वच वर्मवर्णचूर्णचुरादिभ्यो णिच हेतुमति च कण्वादिभ्यो यक् कुपूधूपविच्छिपणिपणिभ्य आयः ऋतेरियङ् कमेर्निङ् आयादयार्धधातुके वा सनाद्यन्ता धातवः शताशीलृलुटोः सिब्बहुलन् लेटि कास्प्रत्ययादाममन्त्रे लिटि विजादेश्च गुरुमतो नृच्छः दयायासश्च कुशविदजागृभ्योऽन्यतरस्यां भ्रीह्रीभ्रुवां श्रुवच्च क्रैचानुप्रयुज्यते लिटि विदां कुर्वन्त्वित्यन्यतरस्याम् अभ्युत्सादयां प्रजनयाञ्चिकयां रमयामकः पावयां क्रियाद्विदामक्रन्निति छन्दसि श्लीलुङ्गी श्लेषिच शल इगुपधादनिटक्सः श्लिशालिङ्गने नदृशः निःश्रीदृशृभ्यः कर्तरि छन्द् विभाषाध्येष्योः गुपेश्छन्दसि नोनयति ध्वनेत्येलयर्दयति नोनेति ध्वनेत्येलयर्दयत्
यर्दयतिभ्यः अस्य तिवक्तिख्यातिभ्यो लिपिशिचिह्वश्च आत्मनेपदेष्वन्यतरस्य कुशादिद्युताद्युलुदितः परस्मैपदेषु सर्तिशास्त्यर्तिभ्यश्च इरितो वा जृस्तम्भुं मृचु मृचु कृचु क्लुचु ग्लुञ्चुष्विभ्यश्च कृमृदृर्हिभ्यश्छन्दसि चिन्ते पदः दीपजनबुधपूरितायिभ्यायिभ्योऽन्यतरस्य अचः कर्मकर्तरि तुभश्च न रुधः तपोनुतापे च चिन्भावकर्मणोः सार्वधातुके यक् कर्तरिषप् विवादिभ्यश्यन् वाभ्राशभ्राशभ्रमुक्रमुक्लमुक्त्रसित्रुटिलशः यशोनुपसर्गात् संयसश्च स्वादिभ्यश्नुः श्रुवश्रुच अक्षोण्यतरस्यां तनूकरणे तक्षः तुदादिभ्यश्चः रुधादिभ्यश्नं तनादिक्रिभ्य उः धिन्विकृण्योरच क्रियादिभ्यश्न स्तन्भुस्तुन्भुस्कन्भुस्कुन्भुश्च फलश्नश्चानद्धौ छन्दसि शायजपि धन्यवादः भगिनी धन्यवादः अनिता श्रीवास्तव अनिता भगिनी नमस्कार सर नमस्कार 3161 ओके स्टार्ट दीप जन बुद्ध पूरितायिभ्यायिभ्योऽन्यतरस्याम् अचः कर्म कर्तरि दुहश्च न रुधः तपोनुतापे च चिन्भावकर्मणोः सार्वधातुके यक् कर्तरिषप् दिवादिभ्यश्यन् वाभ्राशभ्राशभ्रमुक्रमुक्लमुत्रसित्रुटिलशः यस्योनुपसर्गात् संयसश्च स्वादिभ्यः स्नुः श्रुवः श्रुच अक्षोण्यतरस्यां तनूकरणतक्षः तुदादिभ्यः शः रुधादिभ्यः श्नं तनादिकृभ्य उः धिन्विकृण्व्यर्च क्रियादिभ्यः श्न स्तन्भुस्तुन्भुस्कन्भुस्कुन्भुस्कुन्भ्यः श्नुषश्च फलश्नशानझै छन्दसि शायजपि ययत्ययो बहुलं निन्द्याशिष्यं कर्मवत् कर्मणा तुल्यक्रियः तपस्तपः कर्म कस्यैव न दुहस्मि नमाम यक्षिणौ कुशिरजो प्राचाङ्क्ष्यन् परस्मै पदं च धातोः तत्रोपपदं सप्तमीस्थं कृदत वासस्वरूपो स्त्रियां कृत्याः तव्यत् तव्यनीयरः अचोयत् पौरपधात् पौरदुपधात् सखिसहोश्च गदमदचर यमश्चानुपसर्गे अवद्यपन्यवर्यागर्यपणितव्या निरोधेषु. That's it, sir, for this time. धन्यवादः. Very happy that you could chant. श्यामला रामचंद्रन. नमस्कारः. तृतीयाध्याय द्वितीयः पादः. कर्मण्यन् वावामश्च आतोनुपसर्गे कः सुपिस्तः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समीख्यः गापोष्टक् हरतेरनुद्यमनेच् वयसि च आङ्गिताच्छील्ये अर्हः स्तम्भकर्णयोरमिजपोः
शमिधातो संख्यायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि क्रियो हेतुताच्छील्यानुलोम्येषु दिवा विभानिशा प्रभा भास्कारान्तानन्दादि बहुनान्दी किं लिपि लिपि बलिभक्ति कर्तृचित्र क्षेत्र संख्या जंघा बाह्वहर यत् तद धनुररुषु कर्मणि वृथौ न शब्द श्लोक कलह गाथा वैरचाटु सूत्र मंत्र पदेषु स्तंभ चक्रितोरिन् हरते धृतिनाथयो पशौ फले ग्रहिरात्मंभरिश्च छन्दसि वनसनरक्षिमथाम् एजेकश् नासिकास्तनयोर्ध्मा धेटोः नाडीमुष्ट्योश्च उदिकूले रुजिवहोः वहाभ्रेलिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरं मदपाणिन्धमाश्च प्रियवशे वद खच् द्विषत् परयोस्तापेः वाचि यमो व्रते भूसर्वयोर्दारि Shall I continue? दारिसहो पूः सर्वयोर्दारिसहोः सर्वकूला थैंक यू जानकी भगिनी। नमस्ते महोदय। महोदय 80 तृतीय अध्याय प्रथम पाद 60 to 80 चिन्ते पदः दीपजन बुध पूरिताइप्यायिभ्यो अन्यतरस्याम् अचः कर्म कर्तरि दुहश्च नरुदः तपो अनुतापे द महाप्राण नोकजन न सुनो नरुधः नरुद्धः तपोनुतापे च चिन्भावकर्मणोः सार्वधातुके यक् कर्तरि शप् दिवादिभ्यश्यन् वा भ्राशभ्लाशभ्रमुक्रमुक्लमु त्रसि त्रुटिलशः यसोऽनुपसर्गात् संयसश्च स्वादि संयसश्च स्वादिभ्यश्नुः श्रुवश्रु च अक्षो अन्यतरस्यां तनूकरणे तक्षः तुदादिभ्यश्शः रुधादिभ्यश्नं तनादिकृभ्य उः धिन्विकृन्व्योर्च कृन्व्योरच धिन्विकृन्व्योरच क्रयादिभ्यश्ना। अस्तु धन्यवादः। अस्तु समयः जातः। अद्य अत्रैव समापयामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। सर्वेभ्यः राम राम राम। श्वः मिलामः।